ओम नमो भगवते वासुदेवाय। अथ तृतीयोऽध्यायः। नारद उवाच, ज्ञानयज्ञं करिष्यामि शुकशास्त्रकथोज्ज्वलं, भक्तिज्ञानविरागाणां स्थापनार्थं प्रयत्नतः। कुत्र कार्यो मया यज्ञः, स्थलं तद्वाच्यतामिह। महिमा शुकशास्त्रस्य वक्तव्यो वेदपारगैः, कियद्भिर्दिवसैः श्राव्या श्रीमद्भागवती कथा। को विधिस्तत्र कर्तव्यो ममेदं ब्रुवतामितः। कुमारा ऊचुः, शृणु नारद वक्ष्यामो विनम्राय विवेकिने। गङ्गाद्वारसमीपे तु तटमानन्दनामकं, नानाऋषिगणैर्जुष्टं देवसिद्धनिषेवितं, नानातरुलताकीर्णं नवकोमलवालुकं, रम्यमेकान्तदेशस्थं हेमपद्मसुसौरभं, यत्समीपस्थजीवानां वैरं चेतसि न स्थितं। ज्ञानयज्ञस्त्वया तत्र कर्तव्यो हि अप्रयत्नतः। अपूर्वरसरूपा च कथा तत्र भविष्यति। पुरस्थं निर्बलं चैव जराजीर्णकलेवरं, तद्वयं च पुरस्कृत्य भक्तिस्तत्रागमिष्यति। यत्र भागवती वार्ता तत्र भक्त्यादिकं व्रजेत्। कथाशब्दं समाकर्ण्य तत्रिकं तरुणायते। सूत उवाच, एवमुक्त्वा कुमारास्ते नारदेन समं ततः गङ्गातटं समाजग्मौ कथापानाय सत्वराः। यदा यातास्तटं ते तु तदा कोलाहलोऽप्यभूत्। भूर्लोके, देवलोके च ब्रह्मलोके तथैव च श्रीभागवतपीयूषपानाय रसलम्पटाः। धावन्तोऽप्याययुः सर्वे, प्रथमं ये च वैष्णवाः। भृगुर्वसिष्ठश्चवनश्च गौतमो मेधातिथिर्देवलदेवरातौ, रामस्तथा गादिसुतश्च शाकलो मृकण्डुपुत्रा त्रिजपिप्पलादाः। योगेश्वरौ, व्यासपराशरौ च छायाशुको जाजलिजन्मुख्याः। सर्वेऽप्यमी मुनिगणाः सह पुत्रशिष्याः, स्वस्त्रीभिराययुरतिप्रणयेन युक्ताः। वेदान्तानि च वेदाश्च मन्त्रास्तन्त्राः समूर्तयः, दशसप्तपुराणानि षट्शास्त्राणि तथा ययुः। गङ्गाद्यासरितस्तत्र पुष्करादिसरांसि च क्षेत्राणि च दिशः सर्वा, दण्डकादिवनानि च नगादयो ययुस्तत्र देवगन्धर्वदानवाः। गुरुत्वात्तत्र नायातान् भृगुः सम्बोध्य चानयत्। दीक्षिता नारदेनाथ दत्तमासनमुत्तमं, कुमारा वन्दिता सर्वैर्निषेदुः कृष्णतत्पराः। वैष्णवाश्च विरक्ताश्च न्यासिनो ब्रह्मचारिणः, मुखभागे स्थितास्ते च तदग्रे नारदस्थितः। एकभागे ऋषिगणास्तदन्यत्र दिवौकसः, वेदोपनिषदोऽन्यत्र तीर्थान्यत्र स्त्रियोऽन्यतः। जयशब्दो नमः शब्दः शङ्खशब्दस्तथैव च चूर्णलाजा प्रसूनानां निक्षेपः सुमहानभूत्। विमानानि समारुह्य कियन्तो देवनायकाः, कल्पवृक्षप्रसूनैस्तान् सर्वांस्तत्र समाकिरन्। सूत उवाच, एवं तेष्वेकचित्तेषु श्रीमद्भागवतस्य च माहात्म्यमुचिरे स्पष्टं नारदाय महात्मने। कुमारा ऊचुः, अथ ते वर्ण्यते अस्माभिर्महिमा शुकशास्त्रजः, यस्य श्रवणमात्रेण मुक्तिः करतले स्थिता। सदा सेव्या सदा सेव्या श्रीमद्भागवती कथा, यस्या श्रवणमात्रेण हरिश्चित्तं समाश्रयेत्। ग्रन्थोऽष्टादशसाहस्रो, द्वादशस्कन्धसंमितः। परीक्षिच्छुकसंवादः, शृणु भागवतं च तत्। तावत् संसारचक्रेऽस्मिन् भ्रमते ज्ञानतः पुमान्, यावत् कर्णगता नास्ति शुकशास्त्रकथाक्षणं, किं श्रुतैर्बहुभिः शास्त्रैः पुराणैश्च भ्रमावहैः। एकं भागवतं शास्त्रं मुक्तिदानेन गर्जति। कथा भागवतस्यापि नित्यं भवति यद्गृहे, तद्गृहं तीर्थरूपं हि वसतां पापनाशनम्। अश्वमेधसहस्राणि, वाजपेयशतानि च शुकशास्त्रकथायाश्च कलां नार्हन्ति षोडशीं। तावत् पापानि देहेऽस्मिन् निवसन्ति तपोधनाः, यावन्न श्रूयते सम्यक् श्रीमद्भागवतं नरैः। न गङ्गा, न गया काशी, पुष्करं न प्रयागकं, शुकशास्त्रकथायाश्च फलेन समतां नयेत्। श्लोकार्धं श्लोकपादं वा नित्यं भागवतोद्भवं पठस्वस्वमुखेनैव यदीच्छसि परां गतिं। वेदादिर्वेदमाता च पौरुषं सूक्तमेव च, त्रयी भागवतं चैव द्वादशाक्षर एव च। द्वादशात्मा प्रयागश्च कालः संवत्सरात्मकः,
ब्राह्मणाश्चाग्निहोत्रं च सुरभिर्द्वादशी तथा तुलसी च वसन्तश्च पुरुषोत्तम एव च एतेषां तत्त्वतः प्राज्ञैर्न पृथग् भावयिष्यते यश्च भागवतं शास्त्रं वाचयेदर्थतो निशं जन्मकोटिकृतं पापं नश्यते नात्र संशयः श्लोकार्धं श्लोकपादं वा पठेत् भागवतं च यः नित्यं पुण्यमवाप्नोति राजसूयाश्वमेधयोः उक्तं भागवतं नित्यं कृतं च हरिचिन्तनं तुलसीपोषणं चैव धेनूनां सेवनं समम् अन्तकाले तु येनैव श्रूयते शुकशास्त्रवाक् प्रीत्या तस्यैव वैकुण्ठं गोविन्दोऽपि प्रयच्छति हेमसिंहयुतं चैतद्वैष्णवाय ददाति च कृष्णेन सह सायुज्यं सपुमान् लभते ध्रुवम् आजन्ममात्रमपि येन शठेन किञ्चित् चित्तं विधाय शुकशास्त्रकथान पीता चाण्डालवच्च खरवद्वत तेन नीतं मिथ्या स्वजन्म जननी जनि दुःखभाजा जीवच्छवो निगदितः स तु पापकर्मा येन श्रुतं शुककथावचनं न किञ्चित् धिक्तं नरं पशुसमं भुविभाररूपमेवं वदन्ति दिवि देवसमाजमुख्याः दुर्लभैव कथा लोके श्रीमद्भागवतोद्भवा कोटिजन्मसमुत्थेन पुण्येनैव तु लभ्यते तेन योगनिधे धीमन् श्रोतव्यासा प्रयत्नतः दिनानां नियमो नास्ति सर्वदा श्रवणं मतं सत्येन ब्रह्मचर्येण सर्वदा श्रवणं मतम् अशक्यत्वात् कलौ बोध्यो विशेषोऽत्र सुकाज्ञया मनोवृत्तिजयश्चैव नियमाचरणं तथा दीक्षां कर्तुमशक्यत्वात् सप्ताहश्रवणं मतं श्रद्धातः श्रवणे नित्यं माघे तावद्धि यत्फलं तत्फलं शुकदेवेन सप्ताहश्रवणे कृतं मनसश्चाजयात् रोगात् पुंसां चैवायुषक्षयात् कलेर्दोषबहुत्वाच्च सप्ताहश्रवणं मतं यत्फलं नास्ति तपसा न योगेन समाधिना अनायासेन तत्सर्वं सप्ताहश्रवणे लभेत् यज्ञात् गर्जति सप्ताहः सप्ताहो गर्जति व्रतात् तपसो गर्जति प्रोच्चैस्तीर्थान्नित्यं हि गर्जति योगात् गर्जति सप्ताहो ध्यानात् ज्ञानाच्च गर्जति किं ब्रूमो गर्जनं तस्य रे रे गर्जति गर्जति शौनक उवाच साश्चर्यमेतत् कथितं कथानकं ज्ञानादिधर्मान् विगणय्य साम्प्रतं निःश्रेयसे भागवतं पुराणं जातं कुतो योगविदादिसूचकं सूत उवाच यदा कृष्णो धरां त्यक्त्वा स्वपदं गन्तुमुद्यतः एकादशं परिश्रुत्याप्युद्धवो वाक्यमब्रवीत् उद्धव उवाच त्वं तु यास्यसि गोविन्द भक्तकार्यं विधाय च मच्चित्ते महती चिन्ता तां श्रुत्वा सुखमावह आगतोऽयं कलिर्घोरो भविष्यन्ति पुनः खलाः तत्सङ्गेनैव सन्तोऽपि गमिष्यन्त्युग्रतां यदा तदा भारवती भूमिर्गोरूपेयं कमाश्रयेत् अन्यो न दृश्यते त्राता त्वत्तः कमललोचन अतः सत्सुदयां कृत्वा भक्तवत्सलमाव्रज भक्तार्थं सगुणो जातो निराकारोऽपि चिन्मयः त्वद्वियोगेन ते भक्ता कथं स्थास्यन्ति भूतले निर्गुणोपासने कष्टमतः किञ्चिद्विचारय इत्युद्धववच श्रुत्वा प्रभासे चिन्तयद्धरिः भक्तावलम्बनार्थाय किं विधेयं मयेति च स्वकीयं यद्भवेत्तेजस्तच्च भागवते दधात् तिरोधाय प्रविष्टोऽयं श्रीमद्भागवतार्णवं तेनेयं वाङ्मयी मूर्तिः प्रत्यक्षा वर्तते हरेः सेवनाच्छ्रवणात् पाठात् दर्शनात् पापनाशिनी सप्ताहश्रवणं तेन सर्वेभ्योऽप्यधिकं कृतं साधनानि तिरस्कृत्य कलौ धर्मोऽयमीरितः दुःखदारिद्र्यदौर्भाग्यपापप्रक्षालनाय च कामक्रोधजयार्थं हि कलौ धर्मोऽयमीरितः अन्यथा वैष्णवी मायादेवैरपि सुदुश्चजा कथं त्याज्या भवेत् पुंभिः सप्ताहोतः प्रकीर्तितः सूत उवाच एवं नगाः श्रवणोरुधर्मे प्रकाश्यमाने ऋषिभिः सभायाम् आश्चर्यमेकं समभूत् तदानीं तदुच्यते संशृणु शौनकत्वं भक्तिसुतौ तौ तरुणौ गृहीत्वा प्रेमैकरूपा सहसा विरासीत् श्रीकृष्णगोविन्द हरे मुरारे नाथेति नामानि मुहुर्वदन्ति तां चागतां भागवतार्थभूषां सुचारुवेषां ददृशुः सदस्याः कथं प्रविष्टा कथमागतेयं मध्ये मुनीनामिति तर्कयन्तः ऊचुः कुमारा वचनं तदानीं कथार्थतो निष्पतिताधुनेयम् एवं गिरः सा ससुता निशम्य सनत्कुमारं निजगादनम्रा भक्तिरुवाच
भवद्भिरद्यैव कृतास्मि पुष्टा कलिप्रणष्टापि कथारसेन क्वाहं तु तिष्ठाम्यधुना ब्रुवन्तु ब्रह्मा इदं तां गिरमूचिरेते भक्तेषु गोविन्दस्वरूपकर्त्री प्रेमैकधर्त्री भवरोगहन्त्री सा त्वं च तिष्ठस्व सुधैर्यसंश्रया निरन्तरं वैष्णवमानसानि ततोऽपि दोषा कलिजा इमे त्वां द्रष्टुं न शक्ता प्रभवोऽपि लोके एवं तदाज्ञावसरेऽपि भक्तिस्तदा निषण्णा हरिदासचित्ते सकलभुवनमध्ये निर्धनास्तेऽपि धन्या निवसति हृदि येषां श्रीहरेर्भक्तिरेका हरिरपि निजलोकं सर्वथातो विहाय प्रविशति हृदि तेषां भक्तिसूत्रोपनद्धः ब्रूमोद्यते किमधिकं महिमानमेवं ब्रह्मात्मकस्य भुवि भागवताभिधस्य यत्संश्रयान्निगदिते लभते सुवक्ता श्रोतापि कृष्णसमतामलमन्यधर्मैः ओम स्वस्ति श्री पद्मपुराणे उत्तरखंडे श्रीमद्भागवत महात्म्ये भक्तिकष्टनिवर्तनं नाम तृतीयोऽध्यायः श्रीकृष्णार्पणमस्तु नमोऽस्तु ते महायोगिन् प्रपन्नमनुषाधिमां यथा त्वच्चरणां भोजे रतिः स्यादनपायिनी।